श्री सीतारामाभ्याम् नमः। श्रीमद्वाल्मीकिरामायणम् बालकाण्ड प्रथमः सर्गः। ॐ तपस्वाध्यायनिरतम् तपस्वी वाग्विदाम् वरम् नारदम् परिपप्रच्छ वाल्मीकिम् मुनिपुङ्गवम्। कोऽन्वस्मिन् साम्प्रतम् लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को नसूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। एतदिच्छाम्यहम् श्रोतुम् परम् कौतूहलम् हि मे महर्षे त्वम् समर्थोऽसि ज्ञातुमेवम् विधम् नरम्। श्रुत्वा चैतत् त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहम् बुद्ध्वा तैर्युक्तः श्रूयताम् नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरको महेश्वासो गूढजत्रुः अरिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानाम् च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वच्यः समाधिमान् प्रजापतिसमः श्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता
रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवीसमः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवम् गुणसम्पन्नम् रामम् सत्यपराक्रमम् ज्येष्ठम् श्रेष्ठगुणैर्युक्तम् प्रियम् दशरथसुतम् प्रकृतीनाम् हितैर्युक्तम् प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकेयी पूर्वम् दत्तवरा देवी वरमेनम् अयाचत विवासनम् च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतम् रामम् दशरथः प्रियम् स जगामवनम् वीरः प्रतिज्ञाम् अनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तम् व्रजन्तम् प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरम् दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यम् प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणाम् उत्तमावधूः सीताप्यनन्यया
ह्यनुगता रामम् शशिनम् रोहिणी यथा पौरैरनुगतो दूरम् पित्रा दशरथेन च शृङ्गिबेरपुरे सूतम् गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिम् प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनम् गत्वा नदीतीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथम् कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशाः तत्र तेऽन्यवसन् सुखम् चित्रकूटम् गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गम् जगाम विलपन् सुतम् मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यम् महाबलः स जगामवनम् वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानम् रामम् सत्यपराक्रमम् अयाचद्भ्रातरम् रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामम् वचोऽब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशात् राज्यम् रामो महाबलः पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः निवर्तयामास ततो भरतम् भरताग्रजः स कामम् अनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोत्राज्यम् रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् रामो राजीवलोचनः विराधम् राक्षसम् हत्वा
शरभङ्गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा अगस्त्यवचनाच्चैव जग्राहेन्द्रम् शरासनम् खड्गम् च परमप्रीतः तूणीकाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् स तेषाम् प्रतिशुश्राव राक्षसानाम् तथा वने प्रतिज्ञातश्च रामेण वधः संयतिरक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखावाक्यादुद्युक्तान् सर्वराक्षसान् खरम् त्रिशिरसम् चैव दूषणम् चैव राक्षसम् निजघानरणे रामः तेषाम् चैव पदानुगान् वने तस्मिन्निवसता जनस्थाननिवासिनाम् रक्षसाम् निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधम् श्रुत्वा रावणः क्रोधमूर्च्छितः सहायम् वरयामास मारीचम् नाम राक्षसम् वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यम् रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदम् तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्याम् रामस्य गृध्रम् हत्वा जटायुषम् गृध्रम् च निहतम् दृष्ट्वा हृताम् श्रुत्वा च मैथिलीम् राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसम् सन्ददर्शः कबन्धम् नाम रूपेण विकृतम् घोरदर्शनम्
तम् निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चाप्यकथयामास शबरीम् धर्मचारिणीम् श्रमणीम् धर्मनिपुणाम् अभिगच्छेति राघव सोऽभ्यगच्छन्महातेजाः शबरीम् शत्रुसूदनः शबर्या पूजितः सम्यग्रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वम् कंसद्रामो महाबलः आदितस्तद्यथावृत्तम् सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः चकारसख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामायावेदितम् सर्वम् प्रणयाद्दुःखितेन च प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति वालिनश्च बलम् तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीन्नित्यम् वीर्येण राघवे राघवप्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णम् दशयोजनम् बिभेद च पुनस्तालान् सप्तैकेन महेशुना गिरिम् रसातलम् चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धाम् रामसहितो जगाम च गुहाम् तदा ततो गद्यत् हरिवरः सुग्रीवो हेमपिङ्गळः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा ताराम् सुग्रीवेण समागतः निजघान च तत्रैनम् शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे
सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत्। स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजाम्। ततो वृद्धस्य वचनात् सम्पातेर्हनुमान् बली शतयोजनविस्तीर्णम् पुप्लुवे लवणार्णवम्। तत्र लङ्काम् समासाद्य पुरीम् रावणपालिताम् ददर्श सीताम् ध्यायन्तीम् अशोकवनिकाम् गताम्। निवेदयित्वाभिज्ञानम् प्रवृत्तिम् च निवेद्य च समाश्वास्य च वैदेहीम् मर्दयामास तोरणम्। पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षम् च निष्पिष्य ग्रहणम् समुपागमत्। अस्त्रेणोन्मुक्तमात्मानम् ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया। ततो दग्ध्वा पुरीम् लङ्काम् ऋते सीताम् च मैथिलीम् रामाय प्रियमाख्यातुम् पुनरायान् महाकपिः। सोऽभिगम्य महात्मानम् कृत्वा रामम् प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्टासीतेति तत्त्वतः। ततः सुग्रीवसहितो गत्वा तीरम् महोदधेः समुद्रम् क्षोभयामास शरैरादित्यसन्निभैः। दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः। समुद्रवचनाच्चैव नलम् सेतुमकारयत्। तेन गत्वा पुरीम् लङ्काम् हत्वा रावणमाहवे रामः सीतामनुप्राप्य पराम् व्रीडामुपागमत्। तामुवाच ततो रामः परुषम् जनसंसदि अमृष्यमाणा सा सीता विवेश ज्वलनम् सती। ततोऽग्निवचनात् सीताम् ज्ञात्वा विगतकल्मषाम् बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः।
कर्मणा तेन महता त्रैलोक्यम् सचराचरम् तदेवर्षिगणम् तुष्टम् राघवस्य महात्मनः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रम् विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरम् प्राप्य समुत्थाप्य च वानरान् अयोध्याम् प्रस्थितो रामः पुष्पकेण सुहृद्वृतः भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकम् रामो हनूमन्तम् व्यसर्जयत् पुनराख्यायिकाम् जल्पन् सुग्रीवसहितश्च सः पुष्पकम् तत्समारुह्य नन्दिग्रामम् ययौ तदा नन्दिग्रामे जटाम् हित्वा भ्रातृभिः सहितो नघः रामः सीतामनुप्राप्य राज्यम् पुनरवाप्तवान् प्रहृष्टो मुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणम् किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यम् भविष्यन्ति पतिव्रताः न चाग्निजम् भयम् किञ्चित् नाप्सुमज्जन्ति जन्तवः न वातजम् भयम् किञ्चित् नापि ज्वरकृतम् तथा न चापि क्षुद्भयम् तत्र न तस्करभयम् तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यम् प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवाम् कोट्ययुतम् दत्त्वा विद्वद्भ्यो विधिपूर्वकम् असङ्ख्येयम् धनम् दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यम् च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकम् प्रयास्यति इदम् पवित्रम् पापघ्नम् पुण्यम् वेदैश्च
संमितम् यः पठेद्रामचरितम् सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् पठन् रामायणम् नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिज्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे प्रथमः सर्गः। द्वितीयः सर्गः। नारदस्य तु तद्वाक्यम् श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिः यथावत् पूजितस्तेन देवर्षिः नारदस्तदा आपृष्ट्वैवाभ्यनुज्ञातः स जगामविहायसम् समुहूर्तम् गते तस्मिन् देवलोकम् मुनिः सदा जगाम तमसातीरम् जाह्नव्यास्त्वविदूरतः स तु तीरम् समासाद्य तमसायामुनिः तदा शिष्यमाह स्थितम् पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदम् तीर्थम् भरद्वाजनिशामय रमणीयम् प्रसन्नाम्बु सन्मनुष्यमनो यथा न्यस्यताम् कलशस्तात दीयताम् वल्कलम् मम इदमेवावगाहिष्ये तमसातीर्थमुत्तमम् एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छतमुने तस्य वल्कलम् नियतो गुरोः स शिष्यहस्तादादाय वल्कलम् नियतेन्द्रियः विचचारः पश्यन् तत्सर्वतो विपुलम् वनम् तस्याभ्यासेतुमिथुनम् चरन्तमनपायिनम् ददर्श भगवान् तत्र क्रौञ्चयोः चारुनिस्वनम् तस्मात्तु मिथुनादेकम् पुमाम् सम्पापनिश्चयः जघानवैरनिलयो निषादस्तस्य पश्यतः तम् शोणितपरीताङ्गम् वेष्टमानम् महीतले भार्या तु निहतम् दृष्ट्वा रुरावकरुणाम् गिरम्
वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै तथा तु तम् द्विजम् दृष्ट्वा निषादेन निपातितम् ऋषेः धर्मात्मनस्तस्य कारुण्यम् समपद्यत ततः करुणवेदित्वात् अधर्मोऽयमिति द्विजः निशाम्य रुदतीम् क्रौञ्चीम् इदम् वचनमब्रवीत् मा निषादप्रतिष्ठान् त्वमगमश्चाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधी काममोहितम् तस्यैवम् ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदम् व्याहृतम् मया चिन्तयन् स महाप्राज्ञः चकारमतिमान् मतिम् शिष्यम् चैवाब्रवीद्वाक्यम् इदम् स मुनिपुङ्गवः पादबद्धोऽक्षरसमः तन्त्रीलयसमन्वितः शोकात्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमम् प्रतिजग्राह संहृष्टः तस्य तुष्टो भवद्गुरुः सोऽभिषेकम् ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्थम् उपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् गुरोः कलशम् पूर्णमादाय पृष्ठतोऽनुजगामः सप्रविश्याश्रमपदम् शिष्येण सह धर्मवित् उपविष्टः कथाश्चान्याः चकारध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयम् प्रभुः चतुर्मुखो महातेजा द्रष्टुम् तम् मुनिपुङ्गवम् वाल्मीकिरथ तम् दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः पूजयामास तम् देवम् पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनम् पृष्ट्वा नामयमव्ययम् अथोपविश्य भगवान् आसने परमार्चिते
वाल्मीकये च ऋषये सन्दिदेशासनम् ततः ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतम् कष्टम् वैरग्रहणबुद्धिना यत्तादृशम् चारुरवम् क्रौञ्चम् हन्यादकारणात् शोचन्नेव मुहुः क्रौञ्चीम् उपश्लोकमिमम् पुनः जगावन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन्मुनिपुङ्गवम् श्लोक एव त्वया बद्धो नात्र कार्या विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयम् सरस्वती रामस्य चरितम् सर्वम् कुरु त्वम् ऋषिसत्तम धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तम् कथय धीरस्य यथा ते नारदात् श्रुतम् रहस्यम् च प्रकाशम् च यद्वृत्तम् तस्य धीमतः रामस्य सह सौमित्रे राक्षसानाम् च सर्वशः वैदेह्याश्चैव यद्वृत्तम् प्रकाशम् यदि वा रहः तच्चाप्यविदितम् सर्वम् विदितम् ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथाम् पुण्याम् श्लोकबद्धाम् मनोरमाम् यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद्रामायणकथा लोकेषु प्रचरिष्यति यावद्रामायणकथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमधश्च त्वम् मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः शिष्यो वाल्मीकिः मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुः श्लोकमिमम् पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः समाक्षरैः चतुर्भिर्यः पादैर्गीतो महर्षिणा
सोऽनुव्याहरणाद्भूयः शोकः श्लोकत्वमागतः तस्य बुद्धिरियम् जाता वाल्मीकेः भावितात्मनः कृत्स्नम् रामायणम् काव्यम् ईदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकारकीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करम् काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च वधम् निशामयध्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः। तृतीयः सर्गः। श्रुत्वा वस्तु समग्रम् तत् धर्मात्मा धर्मसंहितम् व्यक्तमन्वेषते भूयो यद्वृत्तम् तस्य धीमतः उपस्पृश्योदकम् सम्यक् मुनिः स्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम् रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण सराष्ट्रेण यत्प्राप्तम् तत्र तत्त्वतः हसितम् भाषितम् चैव गतिर्यायच्च चेष्टितम् तत्सर्वम् धर्मवीर्येण यथावत् सम्प्रपश्यति स्त्रीतृतीयेन च तथा यत्प्राप्तम् चरता वने सत्यसन्धेन रामेण तत्सर्वम् चान्ववैक्षत ततः पश्यति धर्मात्मा तत्सर्वम् योगमास्थितः पुरा यत्तत्र निर्वृत्तम् पाणावामलकम् यथा तत्सर्वम् तत्त्वतो दृष्ट्वा धर्मेण स महाद्युतिः अभिरामस्य रामस्य चरितम् कर्तुमुद्यतः कामार्थगुणसंयुक्तम् धर्मार्थगुणविस्तरम् समुद्रमिव रत्नाढ्यम् सर्वश्रुतिमनोहरम् स यथा कथितम् पूर्वम् नारदेन महर्षिणा रघुवंशस्य चरितम् चकार भगवान् ऋषिः जन्म रामस्य सुमहद्वीर्यम् सर्वानुकूलताम् लोकस्य प्रियताम् शान्तिम् सौम्यताम् सत्यशीलताम् नानाचित्तविभ्रमम्
चित्रकथाश्चान्याः विश्वामित्रसमागमे जानक्याश्च विवाहम् च धनुषश्च विभेदनम् रामविवादम् च गुणान् दाशरथेस्तथा तथाभिषेकम् रामस्य कैकेय्या दुष्टभावताम् विघातम् चाभिषेकस्य राघवस्य विवासनम् राज्ञः शोकविलापम् च परलोकस्य चाश्रयम् प्रकृतीनाम् विषादम् च प्रकृतीनाम् विसर्जनम् निषादाधिपसंवादम् सूतोपावर्तनम् तथा गङ्गायाश्चापि सन्तारम् भरद्वाजस्य दर्शनम् भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनम् वास्तुकर्मनिवेशम् च भरतागमनम् तथा प्रसादनम् च रामस्य पितुश्च सलिलक्रियाम् पादुकाग्र्याभिषेकम् च नन्दिग्रामनिवासनम् दण्डकारण्यगमनम् विराधस्य वधम् तथा दर्शनम् शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासहास्यामप्यङ्गरागस्य चार्पणम् अगस्त्यदर्शनम् चैव जटायोरभिसङ्गमम् पञ्चवट्याश्च गमनम् शूर्पणख्याश्च दर्शनम् शूर्पणख्याश्च संवादम् विरूपकरणम् तथा वधम् खरत्रिशिरसोः उत्थानम् रावणस्य च मारीचस्य वधम् चैव वैदेह्याहरणम् तथा राघवस्य विलापम् च गृध्रराजनिबर्हणम् कबन्धदर्शनम् चैव पम्पायाश्चापि दर्शनम् शबर्यादर्शनम् चैव हनुमद्दर्शनम् तथा विलापम् चैव पम्पायाम् राघवस्य महात्मनः ऋष्यमूकस्य गमनम् सुग्रीवेण समागमम् प्रत्ययोत्पादनम् सख्यम् वालिसुग्रीवविग्रहम् वालिप्रमथनम् चैव सुग्रीवप्रतिपादनम् ताराविलापम् समयम् वर्षरात्रनिवासनम् कोपम् राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्थापनम् चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानम् च वृक्षस्य बिलदर्शनम्
प्रायोपवेशनम् चापि सम्पातेश्चापि दर्शनम् पर्वतारोहणम् चैव सागरस्य च लङ्घनम् समुद्रवचनाच्चैव मैनाकस्य च दर्शनम् राक्षसीतर्जनम् चैव छायाग्राहस्य दर्शनम् सिंहिकायाश्च निधनम् लङ्कामलयदर्शनम् रात्रौ लङ्काप्रवेशम् च एकस्यापि विचिन्तनम् आपानभूमिगमनम् अवरोधस्य दर्शनम् दर्शनम् रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानम् सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानम् च सीतायाश्चाभिभाषणम् राक्षसीतर्जनम् चैव त्रिजटास्वप्नदर्शनम् मणिप्रदानम् सीतायाः वृक्षभङ्गम् तथैव च राक्षसीविद्रवम् चैव किङ्कराणाम् निबर्हणम् ग्रहणम् वायुसूनोश्च लङ्कादाहाभिगर्जनम् प्रतिप्लवनमेवाथ मधूनाम् हरणम् तथा राघवाश्वासनम् चापि मणिनिर्यातनम् तथा सङ्गमम् च समुद्रेण नलसेतोश्च बन्धनम् प्रतारम् च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गम् वधोपायनिवेदनम् कुम्भकर्णस्य निधनम् मेघनादनिबर्हणम् रावणस्य विनाशम् च सीतावाप्तिमरेः पुरे विभीषणाभिषेकम् च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनम् भरतेन समागमम् रामाभिषेकाभ्युदयम् सर्वसैन्यविसर्जनम् स्वराष्ट्ररञ्जनम् चैव वैदेह्याश्च विसर्जनम् अनागतम् च यत्किञ्चित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे तृतीयः सर्गः। चतुर्थः सर्गः। प्राप्तराज्यस्य रामस्य वाल्मीकिर्भगवान् ऋषिः चकारचरितम् कृत्स्नम् विचित्रपदमात्मवान्। 24,000 श्लोकानामुक्तवान् ऋषिः
तथा सर्गशतान् पञ्च षट्काण्डानि तथोत्तरम् कृत्वापि तन्महाप्राज्ञः स भविष्यम् सहोत्तरम् चिन्तयामास कोऽन्वेतत् प्रयुञ्जीयादिति प्रभुः तस्य चिन्तयमानस्य महर्षेर्भावितात्मनः अगृह्णीताम् ततः पादौ मुनिवेशौ कुशीलवौ तु धर्मज्ञौ राजपुत्रौ यशस्विनौ भ्रातरौ स्वरसम्पन्नौ ददर्शाश्रमवासिनौ स तु मेधाविनौ दृष्ट्वा वेदेषु परिनिष्ठितौ वेदोपबृंहणार्थाय तावग्राहयत प्रभुः काव्यम् रामायणम् कृत्स्नम् सीतायाश्चरितम् महत् पौलस्त्यवधमित्येव चकारचरितौ रतः पाठ्ये गेये च मधुरम् प्रमाणैस्त्रिभिरन्वितम् जातिभिः सप्तभिर्बद्धम् सङ्क्रीलयसमन्वितम् रसैः शृङ्गारकारुण्यहास्यवीरभयानकैः रौद्रादिभिश्च संयुक्तम् काव्यमेतदगायताम् तौ तु गान्धर्वतत्त्वज्ञौ मूर्च्छनास्थानकोविदौ भ्रातरौ स्वरसम्पन्नौ गन्धर्वाविवरूपिणौ रूपलक्षणसम्पन्नौ मधुरस्वरभाषिणौ बिम्बादिवोद्धृतौ बिम्बौ रामदेहात् तथा परौ तौ राजपुत्रौ कार्त्स्न्येन धर्म्यमाख्यानमुत्तमम् वाचो विधेयम् तत्सर्वम् कृत्वा काव्यमनिन्दितौ ऋषीणाम् च द्विजातीनाम् साधूनाम् च समागमे यथोपदेशम् तत्त्वज्ञौ जगतुस्तौ समाहितौ महात्मानौ महाभागौ सर्वलक्षणलक्षितौ तौ कदाचित् समेतानाम् ऋषीणाम् भावितात्मनाम् आसीनानाम् समीपस्थौ इदम् काव्यमगायताम् तच्छ्रुत्वा मुनयः सर्वे बाष्पर्याकुलेक्षणाः साधु साध्वितिताऊचुः परम् विस्मयमागताः ते प्रीतमनसः सर्वे मुनयो धर्मवत्सलाः
प्रशशंसुः प्रशस्तव्यौ गायमानौ कुशीलवौ अहो गीतस्य माधुर्यम् श्लोकानाम् तु विशेषतः चिरनिर्वृत्तमप्येतत् प्रत्यक्षमिव दर्शितम् प्रविश्यतावुभौ सुष्ठुभावम् सम्यगगायताम् सहितौ मधुरम् नृत्तम् सम्पन्नम् स्वरसम्पदा एवम् प्रशस्यमानौ तौ तपः श्लाघ्यैः महात्मभिः संरक्ततरमत्यर्थम् मधुरम् तावगायताम् प्रीतः कश्चिन्मुनिस्ताभ्याम् संस्थितः कलशम् ददौ प्रसन्नो वल्कलम् कश्चिद्ददौ ताभ्याम् महायशाः अन्यः कृष्णाजिनम् प्रादात् मौञ्जीमन्यो महामुनिः कश्चित् कमण्डलुम् प्रादात् यज्ञसूत्रम् तथा परः औदुम्बरीम् ब्रुसीमन्यो जपमालामथा परः ब्रुसीमन्यत्तदा प्रादात् कौपीनमपरो मुनिः ताभ्याम् ददौ तदा हृष्टः कुठारमपरो मुनिः काषायमपरो वस्त्रम् कीरमन्यो ददौ मुनिः जटाबन्धनमन्यस्तु काष्ठरज्जुम् मुदान्वितः यज्ञभाण्डम् ऋषिः कश्चित् काष्ठभारम् तथा परः आयुष्यमपरे प्राहुः मुदा तत्र महर्षयः ददुश्चैव वरान् सर्वे मुनयः सत्यवादिनः आश्चर्यमिदमाख्यानम् मुनिना सम्प्रकीर्तितम् परम् कवीनामाधारम् समाप्तम् च यथाक्रमम् अभिगीतमिदम् गीतम् सर्वगीतेषु कोविदौ आयुष्यम् पुष्टिजनकम् सर्वश्रुतिमनोहरम् प्रशस्यमानौ सर्वत्र कदाचित् तत्र गायकौ रथ्यासु राजमार्गेषु ददर्श भरताग्रजः स्ववेश्मचानीय तदा भ्रातरौ च कुशीलवौ पूजयामास पूजार्हौ रामः शत्रुनिबर्हणः आसीनः काञ्चने दिव्ये स च सिंहासने प्रभुः उपोपविष्टः सचिवैः भ्रातृभिश्च परम् तपः दृष्ट्वा तु रूपसम्पन्नौ तावुभौ नियतस्तदा
उवाच लक्ष्मणम् रामः शत्रुघ्नम् भरतम् तथा श्रूयतामिदमाख्यानम् अनयोर्देववर्चसोः विचित्रार्थपदम् सम्यग्गायकौ तावचोदयत् तौ चापि मधुरम् रक्तम् स्वञ्चितायतनिस्वनम् तन्त्रीलयवदत्यर्थम् विश्रुतार्थमगायताम् ह्लादयत् सर्वगात्राणि मनांसि हृदयानि च श्रोत्राश्रयसुखम् गेयम् तद्बभौ जनसंसदि इमौ मुनी पार्थिवलक्षणान्वितौ कुशीलवौ चैव महातपस्विनौ ममापि तद्भूतिकरम् प्रवक्ष्यते महानुभावम् चरितम् निबोधत ततस्तु तौ रामवचः प्रचोदितौ अगायताम् मार्गविधानसम्पदा स चापि रामः परिषद्गतः शनैः बुभूषयासक्तमना बभूवः। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये वाल्मीकीये बालकाण्डे चतुर्थः सर्गः। पञ्चमः सर्गः। सर्वापूर्वमियम् येषाम् आसीत् कृत्स्ना वसुन्धरा प्रजापतिमुपादाय नृपाणाम् जयशालिनाम् येषाम् सगरो नाम सागरो येन खानितः षष्टिः पुत्रसहस्राणि यम् यान्तम् पर्यवारयन् इक्ष्वाकूणामिदम् तेषाम् राज्ञाम् वंशे महात्मनाम् महदुत्पन्नमाख्यानम् रामायणमिति श्रुतम् तदिदम् वर्तयिष्यामि सर्वम् निखिलमादितः धर्मकामार्थसहितम् श्रोतव्यम् अनसूयया। कोसलो नाम मुदितः स्फीतो जनपदो महान् निविष्टः सरयूतीरे प्रभूतधनधान्यवान्। अयोध्या नाम नगरी तत्रासील्लोकविश्रुता मनुना मानवेन्द्रेण या पुरी निर्मिता स्वयम् आयता 10 च 2 च योजनानि महापुरी श्रीमती 3 विस्तीर्णा सुविभक्तमहापथा राजमार्गेण महता सुविभक्तेन शोभिता मुक्तपुष्पावकीर्णेन
जलसिक्तेन नित्यशः तान् तु राजा दशरथो महाराष्ट्रविवर्धनः पुरीमावासयामास दिवम् देवपतिर्यथा कवाटतोरणवतीम् सुविभक्तान्तरापणाम् सर्वयन्त्रायुधवतीम् उपेताम् सर्वशिल्पिभिः सूतमागधसम्बाधाम् श्रीमतीमतुलप्रभाम् उच्चाट्टालध्वजवतीम् शतघ्नीशतसङ्कुलाम् वधूनाटकसङ्घैश्च संयुक्ताम् सर्वतः पुरीम् उद्यानाम्रवनोपेताम् महतीम् सालमेखलाम् दुर्गगम्भीरपरिघाम् दुर्गामन्यै दुरासदाम् वाजिवारणसम्पूर्णाम् गोभिरुष्ट्रैः खरैस्तथा सामन्तराजसङ्घैश्च बलिकर्मभिरावृताम् नानादेशनिवासैश्च वणिग्भिरुपशोभिताम् प्रासादैरत्नविकृतैः पर्वतैरुपशोभिताम् कूटागारैश्च सम्पूर्णाम् इन्द्रस्येवामरावतीम् चित्रामष्टपदाकाराम् वरनारीगणैर्युताम् सर्वरत्नसमाकीर्णाम् विमानगृहशोभिताम् गृहगाढामविच्छिद्राम् समभूमौ निवेशिताम् चालितण्डुलसम्पूर्णाम् इक्षुकाण्डरसोदकाम् दुन्दुभीभिः मृदङ्गैश्च वीणाभिः पणवैस्तथा नादिताम् भृशमत्यर्थम् पृथिव्याम् तामनुत्तमाम् विमानमिव सिद्धानाम् तपसाधिगतम् दिवि सुनिवेशितवेश्मान्ताम् नरोत्तमसमावृताम् ये च बाणैर्न विध्यन्ति विविक्तम् अपरापरम् शब्दवेद्यम् च विततम् लघुहस्ता विशारदाः सिंहव्याघ्रवराहाणाम् मत्तानाम् नर्दताम् वने हन्तारो निशितैः शस्त्रैः बलाद्बाहुबलादपि तादृशानाम् सहस्रैस्ताम्
अभिपूर्णाम् महारथैः पुरीम् आवासयामास राजा दशरथस्तदा तामग्निमद्भिः गुणवद्भिरावृताम् द्विजोत्तमैः वेदषडङ्गपारगैः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैः ऋषिभिश्च केवलैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः। षष्ठः सर्गः। तस्याम् पुर्याम् अयोध्यायाम् वेदवित् सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजनपदप्रियः इक्ष्वाकूणाम् अतिरथो यज्वा धर्मपरो वशी महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः बलवान् निहतामित्रो मित्रवान् विजितेन्द्रियः धनैश्च सङ्ग्रहैश्चान्यैः शक्रवैश्रवणोपमः यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा वसन् जगदपालयत् तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैः स्वैः अलुब्धाः सत्यवादिनः नाल्पसन्निचयः कश्चित् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो ह्यसिद्धार्थो गवाश्व धनधान्यवान् कामी वा न कदर्यो वा नृशंसः पुरुषः क्वचित् द्रष्टुम् शक्यमयोध्यायाम् नाविद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलाः सुसंयताः उदिताः शीलवृत्ताभ्याम् महर्षयैवामलाः नाकुण्डली नामकुटी नास्रग्वी नाल्पभोगवान् नामृष्टो नानुलिप्ताङ्गो नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निः नायज्वा न
क्षुद्रो वा नतः करः कश्चिदासीदयोध्यायाम् न च निर्वृत्तसङ्करः स्वकर्मनिरता नित्यम् ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे न नास्तिको नानृतको न कश्चिदबहुश्रुतः नासूयको न चाशक्तो नाविद्वान् विद्यते तदा नाषडङ्गविदत्रासीत् नाव्रतो नासहस्रदः न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन कश्चिन्नरो वा नारी वा नाश्रीमान्नाप्यरूपवान् द्रष्टुम् शक्यमयोध्यायाम् नापि राजन्यभक्तिमान् वर्णेष्वग्र्यचतुर्थेषु देवतातिथिपूजकाः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः दीर्घायुषो नराः सर्वे धर्मम् सत्यम् च संश्रिताः सहिताः पुत्रपौत्रैश्च नित्यम् स्त्रीभिः पुरोत्तमे क्षत्रम् ब्रह्ममुखम् चासीत् वैश्याः क्षत्रमनुव्रताः शूद्राः स्वधर्मनिरताः त्रीन् वर्णानुपचारिणः सा तेनेक्ष्वाकुनाथेन पुरी सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानाम् पेशलानाममर्षिणाम् सम्पूर्णाकृतविद्यानाम् गुहाकेसरिणामिव काम्भोजविषये जातैः बाह्लीकैश्च हयोत्तमैः वनायुजैः नदीजैश्च पूर्णा हरिहयोत्तमैः विन्ध्यपर्वतजैर्मत्तैः पूर्णा हैमवतैरपि मदान्वितैरतिबलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्पन्नैः वामनादपि च द्विपैः भद्रैर्मन्द्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रमन्द्रैर्भद्रमृगैः मृगमन्द्रैश्च सा पुरी नित्यमत्तैः सदा पूर्णा
नागैरचलसन्निभैः सायोजने च द्वे भूयः सत्यनामा प्रकाशते यस्याम् दशरथो राजा वसन् जगदपालयत् ताम् पुरीम् स महातेजा राजा दशरथो महान् शशास शमितामित्रो नक्षत्राणीव चन्द्रमाः ताम् सत्यनामाम् दृढतोरणर्गलाम् गृहैर्विचित्रैः उपशोभिताम् शिवाम् पुरीमयोध्याम् नृसहस्रसङ्कुलाम् शशास वै शक्रसमो महीपतिः। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षष्ठः सर्गः। सप्तमः सर्गः। तस्यामात्या गुणैरासन् इक्ष्वाकोऽस्तु महात्मनः मन्त्रज्ञाश्चेङ्गितज्ञाश्च नित्यम् प्रियहिते रताः। अष्टौ बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः। धृष्टिर्जयन्तो विजयः सिद्धार्थोऽत्यर्थसाधकः अशोको मन्त्रपालश्च सुमन्त्रश्चाष्टमोऽभवत्। ऋत्विजौ द्वावभिमतौ तस्यास्ताम् ऋषिसत्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तथा परे। विद्याविनीता श्रीमन्तः कुशला नियतेन्द्रियाः श्रीमन्तश्च महात्मानः शास्त्रज्ञा दृढविक्रमाः। कीर्तिमन्तः प्रणिहिता यथा वचनकारिणः तेजः क्षमा यशः प्राप्ताः स्मितपूर्वाभिभाषिणः। क्रोधात् कामार्थहेतोर्वा न ब्रूयुरनुतम् वचः तेषामविदितम् किञ्चित् स्वेषु नास्ति परेषु वा। क्रियमाणम् कृतम् वापि चारेणापि चिकीर्षितम् कुशला व्यवहारेषु सौहृदेषु परीक्षिताः। प्राप्तकालम् तु ते दण्डम् धारयेयुः सुतेष्वपि। कोशसङ्ग्रहणे युक्ता बलस्य च परिग्रहे अहितम् चापि पुरुषम् न विहिंस्युः अदूषकम्। वीराश्च नियतोत्साहा राजशास्त्रमनुष्ठिताः शुचीनाम् रक्षितारश्च
नित्यम् विषयवासिनाम् ब्रह्मक्षत्रम् अहिंसन्तः ते कोशम् समपूरयन् सुतीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलम् शुचीनामेकबुद्धीनाम् सर्वेषाम् सम्प्रजानताम् नासीत् पुरे वा राष्ट्रे वा मृषावादीनरः क्वचित् कच्चिन्न दुष्टस्तत्रासीत् परदाररतो नरः प्रशान्तम् सर्वमेवासीत् राष्ट्रम् पुरवरम् च तत् सुवाससः सुवेशाश्च ते च सर्वे सुशीलिनः हितार्थम् च नरेन्द्रस्य जाग्रतो नयचक्षुषा गुरौ गुणगृहीताश्च प्रख्याताश्च पराक्रमे विदेशेष्वपि विज्ञाताः सर्वतो बुद्धिनिश्चयात् सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः मन्त्रसंवरणे शक्ताः श्लक्ष्णाः सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञाः सततम् प्रियवादिनः ईदृशैस्तैरमात्यैस्तु राजा दशरथो नघः उपपन्नो गुणोपेतैः अन्वशासद्वसुन्धराम् अवेक्षमाणश्चारेण प्रजाधर्मेण रञ्जयन् प्रजानाम् पालनम् कुर्वन् अधर्मम् परिवर्जयन् विश्रुतस्त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः शशास पृथिवीमिमाम् नाध्यगच्छद्विशिष्टम् वा तुल्यम् वा शत्रुमात्मनः मित्रवान्नतसामन्तः प्रतापहतकण्टकः स शशास जगद्राजा दिवम् देवपतिर्यथा तैर्मन्त्रिभिर्मन्त्रहिते नियुक्तैः वृतोऽनुरक्तैः कुशलैः समर्थैः स पार्थिवो दीप्तिमवापयुक्तः तेजोमयैर्गोभिरिवोदितोऽर्कः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तमः सर्गः। अष्टमः सर्गः। तस्य त्वेवम् प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थम् तप्यमानस्य नासीद्वंशकरः सुतः चिन्तयानस्य
यस्य तस्यैवम् बुद्धिरासीन्महात्मनः सुतार्थम् हयमेधेन किमर्थम् न यजाम्यहम् स निश्चिताम् मतिम् कृत्वा यस्तव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः ततो ब्रवीदिदम् राजा सुमन्त्रम् मन्त्रिसत्तमम् शीघ्रमानय मे सर्वान् गुरूंस्तान् सपुरोहितान् ततस्तु मन्त्रः त्वरितम् गत्वा त्वरितविक्रमः समानयत् स तान् सर्वान् समस्तान् वेदपारगान् सुयज्ञम् वामदेवम् च जाबालिमथ काश्यपम् पुरोहितम् वसिष्ठम् च ये चान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदम् धर्मार्थसहितम् श्लक्ष्णम् वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थम् नास्ति वै सुखम् तदर्थम् हयमेधेन यक्ष्यामीति मतिर्मम तदहम् यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथम् प्राप्स्याम्यहम् कामम् बुद्धिरत्र विचार्यताम् ततः साध्रिति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम् ऊचुश्च परमप्रीताः सर्वे दशरथम् वचः सम्भाराः सम्भ्रियन्ताम् ते तुरगश्च विमुच्यताम् सर्वथा प्राप्स्यसे पुत्रान् अभिप्रेतांश्च पार्थिव यस्य ते धार्मिकी बुद्धिः इयम् पुत्रार्थमागता ततः प्रीतो भवद्राजा श्रुत्वा तद्विजभाषितम् अमात्यांश्चाब्रवीद्राजा हर्षपर्याकुलेक्षणः सम्भाराः सम्भ्रियन्ताम् मे गुरूणाम् वचनादिह समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिः विधीयताम् शान्तयश्चाभिवर्धन्ताम् यथाकल्पम् यथाविधि शक्यः प्राप्तुमयम् यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रम् हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः
निहतस्य च यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वम् मे क्रतुरेष समाप्यते तथा विधानम् क्रियताम् समर्थाः करणेष्विह तथेति चाब्रुवन् सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यम् यथा ज्ञप्तम् निशम्यते तथा द्विजास्ते धर्मज्ञा वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुः यथागतम् विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् ऋत्विग्भिः उपदिष्टोऽयम् यथावत्क्रतुराप्यताम् इत्युक्त्वा नृपशार्दूलः सचिवान् समुपस्थितान् विसर्जयित्वा स्वम् वेश्म प्रविवेशमहाद्युतिः ततः स गत्वा ताः पत्नीः नरेन्द्रो हृदयप्रियाः उवाच दीक्षाम् विशत यक्ष्येऽहम् सुतकारणात् तासाम् तेनापि कान्तेन वचनेन सुवर्चसाम् मुखपद्मान्यशोभन्त पद्मानीव हिमात्यये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टमः सर्गः नवमः सर्गः एतत् श्रुत्वा रहस्सूतो राजानम् इदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयम् पुरावृत्तो मया श्रुतः सनत्कुमारो भगवान् पूर्वम् कथितवान् कथाम् ऋषीणाम् सन्निधौ राजन् तव पुत्रागमम् प्रति काश्यपस्य तु पुत्रोऽस्ति विभण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातः तस्य पुत्रो भविष्यति स वने नित्यसंवृद्धो मुनिर्वनचरः सदा नान्यम् जानाति विप्रेन्द्रो नित्यम् पित्रनुवर्तनात् द्वैविध्यम् ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रथितम् राजन् विप्रैश्च कथितम् सदा तस्यैवम् वर्तमानस्य कालः समभिवर्तत अग्निम् शुश्रूषमाणस्य पितरम् च यशस्विनम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अङ्गेषु प्रथितो राजा भविष्यति महाबलः तस्य व्यतिक्रमाद्राज्ञो भविष्यति
दृश्यति सुदारुणा अनावृष्टिः सुघोरा वै सर्वभूतभयावहा अनावृष्ट्याम्